हरे कृष्ण। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिल गुरो भगवन्नमस्ते। శ్రీమన్నారాయణీయం దశకం నంబర్ 21 జంబూద్వీపాదలయందు భగవదుపాసనము మూడవ రాగం. మధ్యోద్భవే భువ ఇలావృత నామ్ని వర్షే గౌరీ ప్రధాన వనితా జని మాతృభాజీ సర్వేణ మంత్రనుతిభిः సముపాస్యమానం సంకర్షణాత్మకమధీశ్వర సంశ్రయే త్వాం. భద్రాశ్వనామక ఇలావృత పూర్వవర్షే భద్రోష్వోభిర్ఋషిభిः పరిణూయమానం కల్పాంతగూఢనిగమోద్ధరణ ప్రవీణం ధ్యాయామి దేవాహయశీర్షతనుం భవంతం. ధ్యాయామి దక్షిణగతే హరివర్షవర్షే ప్రహ్లాదముఖ్యపురుషైः పరిసేవ్యమానం उत्तङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदं नरहरिं भगवन् भवन्तं. वर्षे प्रतीचिललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रदापतिसुतैश्च निषेव्यमाणं तस्या प्रियाय धृतकामतनुं भजे त्वां. रम्येऽप्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथ मनुवर्यसपर्यमाणं भक्तैकवत्सलम् अमत्सरहृत्सुभान्तं मक्षाकृतिं भुवननाथ भजे भवन्तं. पातालभूर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गं संसेविते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परिचिन्मयात्मन्. किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंशाग्रघृष्टघनपृष्ठगरिष्ठवर्ष्मा तं त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते. यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिरामपरिमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो. श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः।